श्री संकटनाशन गणेश स्तोत्रम श्री गणेशाय नमः। नारद उवाच प्रणम्यं शिरसा देव गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं मायुः कामार्थसिद्धये। प्रथम वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णं पिङ्गाक्षं गजवक्रतं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूमवर्ण तथाष्टकं नवम बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसन्ध्यः यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वां यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति नारद पुराणे संकटनाशन गणेश स्तोत्रं सम्पूर्णम्। प्रणम्यं शिरसा देव गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं मायुः कामार्थसिद्धये। प्रथम वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णं पिङ्गाक्षं गजवक्रतं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूमवर्ण तथाष्टकं नवम बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसन्ध्यः यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः।
अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वां यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेस्य प्रसादतः इति नारदपुराणे सङ्कटनाशन गणेशस्तोत्रं सम्पूर्णम्। प्रणम्यं शिरसा देव गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं मायुः कामार्थसिद्धये। प्रथम वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णं पिङ्गाक्षं गजवक्रतं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूमवर्ण तथाष्टकं नवम बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसन्ध्यः यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वां यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेस्य प्रसादतः इति नारदपुराणे सङ्कटनाशन गणेशस्तोत्रं सम्पूर्णम्। प्रणम्यं शिरसा देव गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं मायुः कामार्थसिद्धये। प्रथम वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णं पिङ्गाक्षं गजवक्रतं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूमवर्ण तथाष्टकं नवम बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसन्ध्यः यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं
પુત્રાર્થી લભતે પુત્રાન મોક્ષાર્થી લભતે ગતિમ જપેદ ગણપતિ સ્તોત્રમ ષડબીર્માસે ફલમ લભેત સંવત્સરેણ સિદ્ધિમ ચ લભતે નાત્ર સંશયઃ અષ્ટભ્યો બ્રાહ્મણેભ્યશ્ચ લિખિત્વાં યઃ સમર્પયેત તસ્ય વિદ્યા ભવેત સર્વા ગણેશ્ય પ્રસાદતઃ ઇતિ નારદ પુરાણે સંકટનાશન ગણેશ સ્તોત્રમ સંપૂર્ણમ. પ્રણમ્યં શિરસા દેવ ગૌરીપુત્રં વિનાયકં ભક્તાવાસં સ્મરે નિત્યં માયુઃ કામાર્થસિદ્ધયે પ્રથમ વક્રતુંડં ચ એકદંतं દ્વિતીયકં તૃતીયં કૃષ્ણં પિંગાક્ષં ગજવક્રतं ચતુર્થકં લંબોદરં પંચમ ચ ષષ્ઠં વિકટમેવ ચ સપ્તમ વિઘ્નરાજેન્દ્રં ધૂમવર્ણ તથાષ્ટકં નવમ બાલચંદ્રં ચ દશમં તુ વિનાયકં એકાદશં ગણપતિં દ્વાદશં તુ ગજાનનં દ્વાદશેતાનિ નામાની ત્રિસંધ્યઃ યઃ પઠે નરઃ ન ચ વિઘ્નભયં તસ્ય સર્વસિદ્ધિકરં પ્રભો વિદ્યાર્થી લભતે વિદ્યામ ધનાર્થી લભતે ધનમ પુત્રાર્થી લભતે પુત્રાન મોક્ષાર્થી લભતે ગતિમ જપેદ ગણપતિ સ્તોત્રમ ષડબીર્માસે ફલમ લભેત સંવત્સરેણ સિદ્ધિમ ચ લભતે નાત્ર સંશયઃ અષ્ટભ્યો બ્રાહ્મણેભ્યશ્ચ લિખિત્વાં યઃ સમર્પયેત તસ્ય વિદ્યા ભવેત સર્વા ગણેશ્ય પ્રસાદતઃ ઇતિ નારદ પુરાણે સંકટનાશન ગણેશ સ્તોત્રમ સંપૂર્ણમ. પ્રણમ્યં શિરસા દેવ ગૌરીપુત્રં વિનાયકં ભક્તાવાસં સ્મરે નિત્યં માયુઃ કામાર્થસિદ્ધયે પ્રથમ વક્રતુંડં ચ એકદંतं દ્વિતીયકં તૃતીયં કૃષ્ણં પિંગાક્ષં ગજવક્રतं ચતુર્થકં લંબોદરં પંચમ ચ ષષ્ઠં વિકટમેવ ચ સપ્તમ વિઘ્નરાજેન્દ્રં ધૂમવર્ણ તથાષ્ટકં નવમ બાલચંદ્રં ચ દશમં તુ વિનાયકં એકાદશં ગણપતિં દ્વાદશં તુ ગજાનનં દ્વાદશેતાનિ નામાની
त्रिसन्ध्यः यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेद् गणपति स्तोत्रम् षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वां यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेश्य प्रसादतः इति नारदपुराणे सङ्कटनाशन गणेशस्तोत्रं सम्पूर्णम् प्रणम्यं शिरसा देव गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं मायुः कामार्थसिद्धये प्रथम वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णं पिङ्गाक्षं गजवक्रतं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूमवर्ण तथाष्टकं नवम बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसन्ध्यः यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेद् गणपति स्तोत्रम् षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वां यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेश्य प्रसादतः इति नारदपुराणे सङ्कटनाशन गणेशस्तोत्रं सम्पूर्णम् प्रणम्यं शिरसा देव गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं मायुः कामार्थसिद्धये प्रथम वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णं पिङ्गाक्षं गजवक्रतं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूमवर्ण तथाष्टकं नवम बालचन्द्रं च दशमं तु विनायकम्
एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसन्ध्यः यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वां यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति नारदपुराणे सङ्कटनाशन गणेशस्तोत्रं सम्पूर्णम् प्रणम्यं शिरसा देव गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं मायुः कामार्थसिद्धये प्रथम वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णं पिङ्गाक्षं गजवक्रतं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूमवर्ण तथाष्टकं नवम बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसन्ध्यः यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वां यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति नारदपुराणे सङ्कटनाशन गणेशस्तोत्रं सम्पूर्णम् प्रणम्यं शिरसा देव गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं मायुः कामार्थसिद्धये प्रथम वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णं पिङ्गाक्षं गजवक्रतं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विकटमेव च
सप्तं विघ्नराजेन्द्रं धूमवर्ण तथाष्टकम् नवं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसन्ध्यः यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेद् गणपति स्तोत्रम् षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वां यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेश्य प्रसादतः इति नारदपुराणे सङ्कटनाशन गणेशस्तोत्रं सम्पूर्णम् प्रणम्यं शिरसा देव गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं मायुः कामार्थसिद्धये प्रथम वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णं पिङ्गाक्षं गजवक्रतं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विकटमेव च सप्तं विघ्नराजेन्द्रं धूमवर्ण तथाष्टकं नवं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसन्ध्यः यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेद् गणपति स्तोत्रम् षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वां यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेश्य प्रसादतः इति नारदपुराणे सङ्कटनाशन गणेशस्तोत्रं सम्पूर्णम्।